नवदुर्गास्तोत्रम् ईश्वरो वाचृणुदेवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं पठित्वा च मुच्येत सङ्कटात् अज्ञात्वा कवचं देवी दुर्गामन्त्रं च योजपेत् न चाप्नोति फलं तस्य परं च नरकं व्रजेत् उमादेवी शिरः पातु ललाटे शूलधारिणी चक्षुषी चरी पातु कर्णौ च वरवासिनी सुगन्धानासिकं पातु वदनं सर्वधारिणी जिह्वां च देवी ग्रीवां सौभद्रिका तथा अशोकवासिनी चेतो द्वौ बाहू वज्रधारिणी हृदयं ललितादेवी उदरं सिंहवाहिनी कठिं भगवती देवी द्वावऊरुविन्ध्यवासिनी महाबला च जङ्घे द्वे पादौ भूतलवासिनी एवं स्थितासि देवी त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवी नमोऽस्तु ते